नवग्रहमन्त्राः ॐ कृष्णे रजसा वर्तमानानि मेषजन्नमृतम् मृत्युम् च हिरण्ययेन सपिता रथेना देवो यातिभुवना विपश्यन् अग्निम् भूतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् तद्रुद्राय प्रचेतसे मेरुष्टमायतव्यसे वोचे मशन्तमगुम् हृदे आप्यायः ससमेतु ते विश्वतः स्वामवृष्णियम् भभावाजस्य सङ्गथे अप्सु मे सोमो अब्रवीदन्तर्विश्वानि भेषज अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरीमिमायसलिलानि तक्षत्येकपदी द्विपदी सा चतुष्पदी अष्टापदी नवपदी बभूभुषी सहस्राक्षरा परमे व्योमन् अग्निर्मूर्धा दिवः कपत्पतिः पृथिव्या अयम् अपाङ्गेतागुंशिन्वति श्योना पृथिविभवानक्षरा निवेशनि यच्छानः शर्म सप्रथाः क्षेत्रस्य पतिना वयगुंहितेने वजयामसि गामसमुपोषयुग्मासना मृडातीदृशे उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येन मिष्टापूर्ते सगुंसृजेथामयम् च पुनः कृण्वग्स्त्वा पितरञ्जुवानमन्वातागुंसीत्वयितन्तुमेतम् इदम् विष्णुर्विचक्रमे त्रेथानि दधे पदम् समूढमस्य पागुंसुरे सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपाद् स भूमिम् विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् बृहस्पते अतियजर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्दीद यच्छवसर्तप्रजा ततदस्मासु द्रविणन्धेः चित्रम् ब्रह्मज्ञानम् प्रथमम् पुरस्ताद्विषेमतः सूर्यो येनाः स बुद्ध्या उपमास्य विष्ठाः सतश्च यो निमसतश्च विवः इन्द्रम् वो विश्वतस्परिह वामहेजनेभ्यः अस्माकमस्तु केवलः शुक्रन्ते अन्यद्यजतन्ते अन्यद्विषुरूपे अहनीद्यौरिवासि विश्वाहि माया अवशिस्वधावो भद्राते पूषम् निहरातिरस्तु इन्द्राणि मासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्या अपरम् च न जरसामरते पतिः इन्द्रमरुत्व इह वाहि सोमञ्जसाचार्याते अपि वस्तुतस्य तव प्रणीते तव शूरशर्मन्नापि वासन्ति कवयस्व यज्ञाः शमग्निरग्निभिस्करच्छन्नस्तपतु सूर्यः शम्वारोपात्वरवा अपसृथः यमाय सोमगुम् सुनुत यमाय जुहुता हविः यमगुम्हयज्ञो गच्छत्यग्निदूतो अलङ्कृतः प्रजापतेन त्वदेतान्यो विश्वा जातानि परितापभूव यत्कामास्ते जुहुमस्तन्नो अस्तु वयग्गुस्यामपतयोरयीणाम् कयाश्चित्र आभुवधूती सदा वृधसखा कयाशतिष्ठया भृता आयङ्गौः पृश्न्यरक्रमीदसनम् मातरम् पुनः पितरम् च प्रयम् सुवः नमो अस्तु सर्पेभ्यो ये के च पृथिवीमनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः केतुम् कृण्वन्न केतवेवेशो वर्या अपेशसे समुषद्भिरजा यथाः सचित्रचित्रम् चितयन्तमस्मे चित्रक्षत्रचित्रतमम् वयोधाम् चन्द्रम् रजम् पुरुवीरम् बृहन्तम् चन्द्रचन्द्राभिर्गृणते योऽस्व ब्रह्मादेवानाम् मदवेः कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् श्येनागृध्राणागुस्वधिर्वनागुम् सोमः पवित्रमच्चेतिरेभन्नो ॐ शान्तिः शान्तिः शान्तिः।